विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमान् नित्यं विश्वं नारायणं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति हरिं विश्वस्यात्मेश्वरं शाश्वतं शिवमच्युतम् नारायणं महात्मेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मतत्त्वं नारायणः परः नारायणपरो ध्याता ज्ञानं नारायणः परः जगत् सर्वं दृश्यते श्रूयते विवा अनन्तर्बहिष्टरत् सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवम् रत्नकोशप्रतीकाशकं हृदयं चाद्यभूमुखम् अधो नित्यामितस्यां तेनाभ्यामुपरि तिष्ठति आलमालाकुलं भाति विश्वस्यायतनं महत् सन्ततं शिलाभिस्तुतं भक्त्याकोशसन्निभम् तस्यां सुषितगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानन्यर्विश्वाद्यर्विश्वतोमुखः रुद्रभुग्विभजं तिष्ठन्नाहारमजरत्कविः गिर्यगोत्तमधश्राये रश्मयस्तस्य सन्तता सन्तापयते स्वं देहमापादतलमस्तकः तस्य मध्ये संविशिखा व्यवस्थितः एकतो यथमध्यस्था विष्णुदेवे
गणपति रो गणपति रो गणे रो नमो नमो गणे रो गणपति गणे रो गणपति रो गणपति रो गणे रो गणे रो गणपति गणपति रो गणे रो गणपति गणपति नो गणपति गणपति नो गणपति गणपति नकिति गणपति नमो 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 नमः नमो नमो विष्णु विष्णु देवयज्ञायै देवयज्ञाय अग्ना विष्णु मामाग्ना विष्णु देवयज्ञायै देवयज्ञाय अग्ना विष्णु मा देवयज्ञाय इति देवयज्ञायै अग्ना विष्णु मामाग्ना विष्णु अग्ना विष्णु मामा पतंगमिति पतंगम शिरो अपश्य
अपश्यतुं शिरश्चिरो अपश्यं पतिभिः अपश्यतुं शिरश्चिरो अपश्यं पतिभिः अपश्यं पतिभिः अपश्यं पतिभिः सुरेभिः पतिभिः अपश्यं पतिभिः सुरेभिः पतिभिः सुरेभिरधेनुभिः सुरेभिः पतिभिः सुरेभिरधेनुभिः पतिभिरिति पतिभिः सुरेभिरधेनुभिरधेनुभिः सुरेभिरधेनुभिः देहमानमधेनुभिः सुरेभिः सुरेभिरधेनुभिः देहमानम् सुरेभिरिति सुरेभिः अधेनुभिः देहमानम् देहमानमधेनुभिरधेनुभिः देहमानम् पतत्रि देहमानमधेनुभिरधेनुभिः देहमानम् सतत्रि अधेनुभिरित्यधेनुभिः देहमानम् पतत्रि देहमानम् देहमानम् पतत्रि पतत्रीति पतत्रि अत्राते रूपं ते अत्राते रूपं ते रूपं ते रूपमुत्तममुत्तमं रूपं ते रूपमुत्तमम् रूपमुत्तममपश्यमुत्तममुत्तमं रूपमुत्तममपश्यम् उत्तममपश्यमुत्तममुत्तममपश्यन् जिगीषमाणमपश्यमुत्तममुत्तममपश्यन् जिगीषमाणम् उत्तममित्युत्तमम् अपश्यन् जिगीषमाणम् जिगीषमाणमपश्यन् जिगीषमाणमिषो जिगीषमाणमपश्यन् जिगीषमाणमिषः जिगीषमाणमिष इषो जिगीषमाणम् जिगीषमाणमिष एषो जिगीषमाणम् जिगीषमाणमिष इष एष इष आपदे पद एष इष आपदे आपदे पद आपदे गो पद आपदे गो पदे गो पदे गो गोरिति गोः यदा ते मत्तो मत्तस्ते यदा ते मत्तः ते मत्तो मत्तस्ते ते मत्तो अन्वनुमत्तस्ते ते मत्तो अन्वनुमत्तो मत्तो अनुभोगं भोगमनुमत्तो मत्तो अनुभोगम् अनुभोगम् भोगमन्ननुभोगमानदानत् भोगमन्ननुभोगमानदे भोगमानदानत् भोगम् भोगमानदादादानत् भोगम् भोगमानदात् आनदादादादादादिदिदादादादादिदे आदिदिदादादिप्रतिष्ठो प्रतिष्ठः प्रतिष्ठिति प्रतिष्ठकोषधीरोषधी प्रतिष्ठिति प्रतिष्ठकोषधीः प्रतिष्ठकोषधीरोषधी प्रतिष्ठो प्रतिष्ठकोषधीरजीगरजीगरोषधी प्रतिष्ठो प्रतिष्ठकोषधीरजीगः ओषधीरजीगरजीगरोषधीरोषधीरजीगः अजीगरित्यजीगः अनुत्वारथो रथस्वान्वनुत्वारथः भारतो रथस्वान् भारतो अन्वनुरथस्वान् भारतो अनु रथो अन्वनुरथो रथो अनुमरियो मरियो रथो अनुमरियः अनुमरियो
Mario Mario Anmano Mario Appanna Mario Anmano Mario Appanna Mario Appanna Mario Mario Appanna Mario Mario Appanna Arpanna Arpanna Panna Gabo Gabo Arpanna Panna Gabo Anogabo Gabo Anogabo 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 no Gabo Anogabo Gabo no Gabo no Gabo Gabo no Bhaga Anogabo Gabo Anogabo Alina Alina Gabo Anogabo Alina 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 Gabo Alina Alina Viti Alina Anukata so Anukata Sastavata Vatrata so Anukata Prata Sastavata Vatrata so Prata Sastava Satchadu Satchanda Vatrata so Prata Sastava Satcham Tava Satchadu Satchanda Vatava Satchami Yuriyo Satchanda Vatava Satchami Yuho Satchami Yuriyo Satchadu Satchami Yuranmaniyo Satchadu Satchami Yuranu Yurunmanmi Yuranu Deva Deva Anmi Yuranu Deva Yuranu Deva Deva Anmanu Deva Amire Amire Deva Anmanu Deva Amire Deva Amire Amire Deva Deva Amire Viryam Viryam Amire Deva Deva Amire Viryam Amire Viryam Viryam Amire Amire Viryam Te Te Viryam Amire Amire Viryam Te Viryam Te Te Viryam Viryam Te Naviti Te Katame Krishna Pachyam Krishna Pachyam Me Katame Krishna Pachyam Me Krishna Pachyam Krishna Pachyam Me Krishna Pachyam Tata Krishna Pachyam Me Krishna Pachyam Tata Krishna Pachyam Tata Krishna Pachyam Krishna Pachyam Me Krishna Pachyam Krishna Pachyam Me Krishna Pachyam Nitya Krishna Pachyam Rame Tatame Ramya Ramya Me Tatame Ramya Me Ramya Ramya Me Ramya Stana Ramya Me Ramya Stana Ramya Stana Ramya Ramya Stana Ramya Ramya Stana Name Me Tatame Vasava Vasavo Me Tatame Vasavaha Me Vasavo Vasavo Me Vasavaha Ranya Ranya Vasavo Me Vasavaha Ranya Vasavaha Ranya Ranya Vasavaha Ranya Spata Ranya Vasavaha Ranya Spata Ranya Spata Ranya Spata Vittam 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 goppantam goppantam vittam tata vittam goppantam goppantam vittam tata vittam vittam tame me ta vittam vittam tame me tata me vittam vittam me tata me vittihi
कवित्तिर्मे वित्तिष्ठ वित्तिष्ठ कवित्तिर्वित्तिष्ठ मे कवित्तिर्वित्तिष्ठ मे भूतं भूतं मे गज मे भूतं भूतं मे भूतं गज भूतं मे भूतं च भूतं गज भूतं भूतं च मे च भूतं भूतं च मे मे गज मे भूतिर्भूतिं मे गज मे भूतिः मे भूतिर्भूतिं मे भूतिश्च भूतिं मे भूतिश्च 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 मे च भूतिर्भूतिश्च मे गज मे वसु वसु मे गज मे वसु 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 मे वसु च वसु मे वसु च वसु च वसु वसु च मे च वसु वसु च मे गज मे वसतिर् वसतिर् मे गज मे वसतिः मे वसतिर् वसतिर् मे वसतिश्च च वसतिर् मे वसतिश्च वसतिश्च च वसतिर् वसतिश्च मे च वसतिर् वसतिश्च मे गज मे कर्म मे गज मे कर्म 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 मे कर्म गज कर्म मे कर्म च कर्म गज कर्म कर्म च मे कर्म कर्म च मे गज मे शक्तिर् मे गज मे शक्तिः मे शक्तिः मे शक्तिश्च शक्तिर् मे शक्तिश्च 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 मे शक्तिश्च मे योगक्षेमो नो योगक्षेमः